श्रीमहागणाधिपतये नमः। श्रीगुरुभ्यो नमः। श्रीपादवल्लभनृसिंहसरस्वत्यै नमः। श्रीगुरुदत्तात्रेयाय नमः। दत्तात्रेयं महात्मानं वरदं भक्तवत्सलं प्रपन्नार्तिहरं वन्दे स्मर्तृगामिसनोऽवतु। दीनबन्धुं कृपासिन्धुं सर्वकारणकारणं सर्वरक्षाकरं वन्दे स्मर्तृगामिसनोऽवतु। शरणागतदीनार्तपरित्राणपरायणं नारायणं विभुं वन्दे स्मर्तृगामिसनोऽवतु। सर्वानर्धहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मर्तृगामिसनोऽवतु। ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनं भक्ताभीष्टप्रदं वन्दे स्मर्तृगामिसनोऽवतु। शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः तापप्रशमनं वन्दे स्मर्तृगामिसनोऽवतु। सर्वरोगप्रशमनं सर्वपीडानिवारणम् आपदुद्धरणं वन्दे स्मर्तृगामिसनोऽवतु। जन्मसंसारबन्धघ्नं स्वरूपानन्ददायकं निःश्रेयसपदं वन्दे स्मर्तृगामिसनोऽवतु। जयलाभयसत्कामा दातुर्दत्तस्य यः स्तवं भोगमोक्षप्रदेस्येवं प्रपठेत् सुकृती भवेत् इति श्रीदत्तस्तवं सम्पूर्णम्।